इंद्राय राधिकाय तदालय कृष्णाय कृष्णभक्ताय तद्भक्ताय नमो नमः। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये। अध्याय प्रथम अध्याय। धृतराष्ट्र उवाच। धर्म क्षेत्र, आप लोग भी अपने घर में भगवत गीता सामने रख के आप उसको श्लोकों को साथ साथ उच्चारण कर सकते हैं। धर्म क्षेत्रे कुरुक्षेत्रे संवेतायुस्तव मामका पांडवश्चैव किं कुर्वत संजय। दृष्ट्वा तु संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत्। हस्तेतां पाण्डुपुत्राणाम् आचार्य महतीं च मम व्यूढां द्रुपदपुत्रेण तव शिष्टेन धीमता। अत्र शूरा महेश्वासा भीमार्जुन समायुधि युधानो विराटस्य द्रुपदश्च महारथ इष्टकेतुश्च ईतानां काशीराजस्य वीर्यवान् पुरुजितकुत्तिभोजश्च शव्यश्च नरपुङ्गव युधामन्यश्च विक्रान्त उत्तमजास्त्व वीर्यवान् सौभद्रो द्रौपदेयश्च सर्व एव महारथ। अस्माकं तु विशिष्टात् ये कान्निबोधद्विजोत्तम नायका मम सैन्यस्य संव्यर्थ तान्त्वभीमिते भवान् भीष्मश्च कर्णस्य कृपस्य समितिञ्जय अश्वत्थामा विकर्णस्य सोमदत्तस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविता नानाशस्त्रप्रहरणा सर्वे युद्धविशारद। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं मेतेषां बलं भीमाभिरक्षितम्। अयनेषु सर्वेषु यथा भागम् अवस्थिता भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जयन् हर्षं कुरु वृद्ध पितामहः सिंहनादं विनदोच्चे शङ्खं दद्मो प्रतापवान्। तथा शङ्खश्च वैर्यस्य प्रणवानक गोमुखः सहसेवाभिहन्यन्तः स स्तब्धस्तु मूलोऽभवत्। तथा श्वेतैर्हये युक्ते महति सन्दने स्थितो माधव पाण्डवश्चैव दिव्यो शङ्को प्रदम्मतु। पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जय पाण्डवं दद्मो महाशङ्खं भीमकर्मा वृकोदर। अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिर नकुलः सहदेवस्य सुघोषमणिपुष्पको काश्यश्च परमेश्वासा शिखण्डी च महारथ धृष्टद्युम्नो विराटस्य सात्विकीश्च पराजितः द्रुपदो द्रौपदेयश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहु शङ्खान् दद्मो पृथक् पृथक्। स घोषो धातराष्ट्राणां हृदयानि विदारयत् नभश्च पृथ्वीं चैव तुमुलो व्यनुनादयन्। तत्त्वस्तदां दृष्ट्वा धातराष्ट्रन्न कपिध्वज प्रवर्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डव ऋषिकेशं तदा वाक्यमिदमाह महीपते सेनयोरुभयोर्मध्ये रथं स्थाप्य मेच्युत। ये अर्जुन ने बोला, यावदेतान्तरिक्षेऽहं योधधूकामानवस्थितान् कैर्मया स योद्धव्यस्मरणसमुद्यमे यस्य मानवावेक्षेऽहं य एते अत्र समागता धातराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षव। संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्। भीष्माद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् संवेतान् कुरुनिति। तत्रापश्यस्तान् पार्थ पितॄन्नत पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीस्तथा ससुरान् सुहृदश्चैव सेनयोरुभयोरपि। तान् समीक्ष्य कौन्तेय सर्वा बन्धूनवस्थितान् कृपया पर्याविष्टो विशदन्तिम् अब्रवीत्। अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुष्टं समुपस्थितं
सिदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संस्कृते हस्तात् रक्षेव परिदह्यते न च शक्नोमि स्थातुं रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं जीवितेन वा ये समर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च ते इमेव स्थिता युद्धे प्राणस्त्यक्त्वा धनानि च आचार्या पितरा पुत्रा तथैव च पितामहा मातुला श्वशुरा पौत्रा श्याला सम्बन्धनिस्तथा एतान् हन्तुमिच्छामि गिनतो अपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं न महि कृते निहतधातराष्ट्राणां का प्रीति स जनार्दन पापमेवाश्रयेदस्मान् हत्वेतानाततायिन तस्मान्नार्हा वयं हन्तुं धात्रास्तान् स्वबन्धवान् स्वजनं हि कथं हत्वा सुखिनं श्याम माधव यद्यपि न पश्यन्ति लोभो पातचेतस कुलच्छय कृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापादस्मानि वर्तुतं कुलक्षयं कृतं दोषं प्रपश्यद्दि जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातन धर्मनष्टे कुलं कृत्स्नं धर्मोऽभिवर्त्युत अधर्माभिर्भवात् कृष्ण प्रदुष्यन्ति कुलत्रय स्त्रीषु दुष्टासु वास्नेया जायते वर्णसङ्कर संकरो नरका एव कुलज्ञानां कुलस्य च पतन्ति पितरो वेषां लुप्तपिण्डोदकक्रिय दोषुरेते कुलज्ञानां वर्णसङ्करकारके पुस्त्याधन्ते जातिधर्मा कुलधर्माश्च शाश्वत उत्सन्कुलधर्माणां मनुष्याणां जनार्दन नरके नेतं वासो भवितीत्या अनुशुश्रुमम् अहोवत् महत्पापं कर्तुं व्यवसिता वयं यद्राक्ष्या सुखलोभेन हन्तुं स्वजनमुद्धृता यदि माम प्रतीकारं शस्त्रं शस्त्रपाणय धात्रास्तारणे हन्यस्तन्मे चेमतरं भवेत् संजय उवाच एवमुक्त्वा अर्जुनः शङ्के ततोपस्थोपाविशत् विसज्जसहस्रं चापं शोकसंविघ्नमानसः ओम तत्सत श्रीमद्भगवद्गीतासु विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे अर्जुन विषाद योगा नाम प्रथमो अध्याय। ये प्रथम अध्याय यहाँ पर पूरा होता है। द्वितीय अध्याय संजय उवाच तम तथा कृपयाविष्टम् अस्तु पूर्णाकुलेक्षणम् विसीदन्तमिदं वाक्यमुवाच मधुसूदन श्रीभगवानुवाच कतस्त्वाकस्मलमिदं विस्मये समुपस्थितम् अनार्यजुष्टं स्वर्गम्यं कीर्तिं करमर्जुन क्लैब्यं श्रीभगवानुवाच क्लैब्यं मा स्मगमा पार्थ नेतत्त्वयि पद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तपः अर्जुन उवाच कथं भीष्मामहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हाव परिशोधन गुरुन् हत्वा हि महान् भावान् श्रेयो भोक्तुं भिक्षमपि ह लोके हत्वार्थकामस्तु गुरुन्निहेव पुञ्जीय भोगा नुरुधिर्प्रदिग्धान् न चेतद्विदं कर्तन्यो गरीयो यद्वा जयेम यदि वा नो जयेयु यानेन हत्वा न जिजीविषाम तेव स्थिता प्रमुखे धातराष्ट्रा कार्पण्यदोषो अपहत स्वभाव इच्छामि त्वां धर्मसमूढचेता यच्छेयसह्या निशितं ब्रूहि तन्मे तिष्ठेतहं साधि मां त्वां प्रपन्नम् न हि प्रपश्यामि ममाप्तुनद्यात् यच्छोकमुक्षोक्षणमिन्द्रियाणाम् अवाप्य भूमा सपत्नमृद्धं राज्यं सुराणां चाधिपत्यम् संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेश परन्तप न योत्स्यति गोविन्द मुक्ता तुष्टिं बभूव
तमुवाच ऋषिकेश प्रसन्निव भारत सेनयोरुभयोर्मध्ये विसीदन्तमिदं वच श्रीभगवानुवाच अशोच्यानवशोचस्त्वं प्रज्ञावादस्य वाससे गतासु न गतासुश्च नानुशोचन्ति पंडिता न त्वेवाहं जातु नासं न त्वं नेमे जनाधिप न चैव न भविष्यामः सर्वे वयमतः परम् देवस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्ति धीरशस्त्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदा आगमापयनो नित्या शास्त्रिचक्ष्व भारत यम ही न वितन्त्येते पुरुषं पुरुषर्षभ तं दुःख सुखं धीरं समृतत्वाय कल्पते नासतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दिष्टोऽन्तस्त्वन् योतस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशा अव्यसयस्याश्च न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्योक्ता शरीरिणाम् अनाशिनो प्रमेयस्य तस्मादुदयस्व भारत य एनिवेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् न्यायं भूत्वा भवति वा न भूय अजो नित्यः शाश्वतोऽयं पुराणो नान्यते अन्यमाने शरीरे वेदा विनाशिनं नित्यं य एनमजम् अव्ययं कथं स पुरुषः पार्थ कं घातयति हन्तिकम् वांसांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरो पराणि तथा शरीराणि विहाय जीर्णान्यानि संयाति नवानि नैनं चिन्तन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदन्तयापो न शोषयति मारुतः अच्छेद्यो अयमेधाय्यो सम्यक् क्लेदोऽसुश्चैव च नित्यं सर्वगतं स्थाणु अचलोऽयं सनातनः अव्यक्तोऽयमचिन्तोऽयं विकार्यो अयमुच्यते तस्मादेवं विदित्वेन नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यते मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्व्यं जन्म मृतश्च च तस्मात् परिहार्येऽर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कच्चिदेनमाश्चर्यवद्वति तथैव चान्यम् आश्चर्यवच्चेन मन्यः शृणोति तत्त्वापेन वेद न चैव कश्चित् देहि नित्यमद्वोऽयं देहे यत्सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्मपि चावेक्ष्य न विकम्पतुमर्हसि धर्माद्धियुद्राक्षेयो अन्त्यक्ष तत्र यश्च न विद्यते यद्रक्षया चोपपन्नं स्वर्गधारामपावृतं सुखिनं क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वामिमं धर्म्यं सङ्ग्रामं न करिष्यसि तथा स्वधर्मं कीर्तिं च हित्वा पापमवश्यसि अकृति चापि भूतानि कथयिष्यन्ति ते वद्व्ययां सम्भावितस्य चाकीर्ति मरणादतिरिच्यते मया दृढादुपरतं मत्स्यन्ते त्वां महारथ एषा च त्वं बहुमतो भूत्वा यस्य लाघवम् अवाच्यवादस्य बहुना वदिष्यन्ति तवाहित निन्दन्तस्तु सामर्थ्यं ततो दुःखतरं नु किम् अतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चय सुखदुःखे समे कृत्वा लाभालाभो जयाजयो ततो युद्धाय युज्यस्य नैवं पापमवास्यसि एषा ते अविता सांख्ये बुद्धियोगे त्विमां शृणु बुद्धया युक्तो यया पार्थे सर्वबन्धं प्रहास्यसि नेहा विक्रमणा स्वस्ति सत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात्
विवशात्मिका बुद्धिरेकेह कुरुनन्दन बहुशाखा अन्ता अनन्ताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितं वाचं प्रवदन्त विपश्चिता वेदवादरता पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा जन्म कर्म फलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया अप्रतचेतसां विषयात्मिका बुद्धि समाधो न विधीयते। त्रैगुण्य विषया वेदो निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थौदपाने सर्वतः सम्पुलोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानत कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुः मा ते सङ्गस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गः त्यक्त्वा धनञ्जय सिद्धया सिद्धयो समो भूत्वा समत्वं योग उच्यते दूरेण अभ्यवं कर्म बुद्धियोगा योग्याद्य धनञ्जय बुद्धो शरणमन्विच्य कृपणा फलहेतव बुद्धियुक्तो जहातीह उभे सकृतदुष्कृते तस्माद्योग्याय युज्यस्य योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्ता पदं गच्छन्त नामयम् यदा ते मोहकलिलं बुद्धिवतितिरश्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुति विप्रतिपन्ना ते यदा सा स्थिति निश्चला समाधावचला बुद्धिस्तदा योगमवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थिति किं प्रभासेत किमासीत् पजेत् किम् श्रीभगवानुवाच जहाति यदा कामान् सर्वान् पार्था मनोगतान् आत्मन्येवात्मनं तुष्ट स्थितप्रज्ञस्य दोच्यते दुःखेष्वनुद्विग्नमना सुखेषु विगतस्पृह वीतरागभयक्रोध स्थितिर्विनिरुच्यते या सर्वथा विनश्यश्च तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा सहरते चायं कुर्माङ्गानेव सर्वश इन्द्रियाणीन्द्रियार्थेभ्यश्च प्रज्ञा प्रतिष्ठिता तस्यान् विनिवर्तन्ते निराहारस्य देहिनां रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यततोऽपि कौन्तेय पुरुषस्य विपश्चित इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्पर वसेहि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः संगस्तेषुपजायते संगात् संजायते कामः कामात् क्रोधः विजायते। हम चल रहे हैं अध्याय 2 62 नंबर श्लोक। क्रोधात् भवति सम्मोहः सम्मोहात् स्मृति विभ्रमा स्मृति भ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागदेशवियुक्तेषु रसया इन्द्रियश्चरन् आत्मवश्ये विधेयात्मा प्रसादामधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो वासो बुद्धि पर्यवतिष्ठते नास्ति बुद्धिर्युक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तस्य कुतः सुखम्। इन्द्रियाणां हि चरतां यन्मनो अनुविधीयते तदस्य हरितं प्रज्ञा वायुरनावाविवाम्भसि तस्मादस्य महाबाहु निगृहीतानि सर्वश इन्द्रियाणि इन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्या जागृति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुने आपूर्यमाणामचलं प्रतिष्ठं समुद्रमापा प्रविशन्ति यद्वत्
तद्वत्कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय विहाय कामान्य सर्वान् पुमाश्चरति निःस्पृहः निर्ममो निरङ्कारो स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा अस्य मन्तकालेऽपि ब्रह्मनिर्वाणमिच्छति। ओम तत्सत् श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे सांख्य नामो नाम द्वितीय अध्यायः अथ तृतीय अध्यायः। अर्जुन उवाच ध्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन शक्तिं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिमोहयसीव मे तदेकं वद निश्चयश्च येन श्रेयो माप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भा निष्क्रम्य पुरुषोऽश्नुते न च सन्न्यस्तनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् धार्यतेव स कर्म सर्वप्रकृतिसज्जः गुणे कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्त्विन्द्रियाणि मनसा नियम्य लभतेऽर्जुन कर्मेन्द्रिये कर्मयोगमसक्त स विशिष्यते। नियतं कुरु कर्म त्वं कर्मज्यायो ह्यकर्मणा शरीरयात्रापि च तेन प्रसिद्ध्येत कर्मणा यज्ञार्थकर्मणो अन्यत्र लोकोऽयं कर्मबन्धन तदर्थकर्मं कौन्तेय मुक्तसङ्गः समाचर। सः यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापति अनेन प्रसविष्यत्वमेष भुवस्तिस्त्वकामधुक् देवान् भावयतानेन ते देवा भावयन्तु वा परस्परं भावयन्त श्रेयः परमवाप्स्यत्। इष्टान् भोगानि वो देवा दास्यते यज्ञभाविता ते दत्तान् प्रदायेभ्यो यो भुक्तेस्तेन एव स यज्ञशिष्टाशिनः सन्तो मुच्यते सर्वकिल्बिषे भुञ्जते त्वगं पापा ये पच्यन्तमकारणात्। अन्नाद्भवति भूतानि पर्जन्य अन्नसम्भव यज्ञाद्भवति पर्जन्यो यज्ञकर्म समुद्भव कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्र नानुवर्तयति वय अघायुरिन्द्रिया रामो मोघं पार्थं स जीवति यस्यात्मरतिरेव यस्यादात्मतृप्तश्च मानव आत्मन्येव च सन्तुष्ट तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो न कृतनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रय तस्माद् सक्तं सततं कार्यं कर्म समाचर असक्तो यचरन् कर्म परमाप्नोति पुरुष। कर्मणेव हि संसिद्धिमस्थिता जनकादय लोकसङ्ग्रहमेवापि सम्पश्यत् कर्तुमर्हसि यद् यदाचरति श्रेष्ठ तत्तद्देवेतरो जन स यत् प्रमाणं कुरुते लोकस्थः अनुवर्तते। न मे पार्थस्य कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तं वाप्तव्यं वर्त एव च कर्मणि यदि हेयं न वर्तेयं जातु कर्मणि यतीन्द्रत मम वर्तमान वर्तन्ते मनुष्या पार्थ सर्वश उस्तिदेयुर्मे लोका न कुर्या कर्म चेदहं शङ्करस्य च कर्ता श्यामुपहयन्मामिमा प्रजा। सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद्विद्वांस तथा सक्तस्तु लोकसंग्रहम् न बुद्धिभेदं जनयेद ज्ञानं कर्म संगिनां जो
ये तो सर्वकर्माणि विद्वान् युक्ता समाचरन् प्रकृते क्रियमाणानि गुणे कर्माणि सर्वश अहंकार विमूढ़ात्मा कर्ताहमिति मन्यते तत्विदो महाभावो गुणकर्मा विभागयो गुणागुणेषु वर्तन्त इति मत्वा न संजते प्रकृते गुणसम्मूढ सज्जन्ते गुणकर्मसु तान् कृष्णन् विदो मन्दान् कृष्ण भिन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशी निर्ममो भूत्वा यद्यस्व विगतज्वर ये मे मतमिदं नित्यमनुतिष्ठन्ति मानव श्रद्धावन्तो अनुसूयन्तो मुच्यन्ते ते अपि कर्मभिः ये त्वेद अभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञान विमूढास्त्वा विद्धि नष्टा चेतसा तदसंचेष्टते स्वस्या प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहं किं करिष्यति इन्द्रियास्यार्थे रागदेशो व्यवस्थितो तयोर्नवसामगच्छेतो तस्य परिपन्थिनो श्रेयान् स्वधर्मो विगुणः परधर्मात् अनुतिष्ठता स्वधर्मे निधनं श्रेय परधर्मो भयावह अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुष अनिच्छन्नपि वाष्णेय बलादेव नियोजित श्रीभगवानुवाच काम एष क्रोध एष रजो गुणसमुद्भव महासनो पाप्मा विद्धि येन मे वैरिणम् धूमेनाव्रियते वह यदार्सो मलेन च यतोल्बेनावृतो गर्भस्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेण नलेन च इन्द्रियाणि मनोबुद्धि तस्याधिष्ठानमुच्यते एतद्विमोहयत्येष ज्ञानमावृत्तदेहिनम् तस्मात्मिन्द्रियाण्यादौ नियम्मा भरतर्षभ पाप्मानं प्रजहीयेनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्यो आयुरेन्द्रियेभ्यः परं मनसस्तु परा बुद्धि यो बुद्धि परतस्तु स एव बुद्धि परं बुद्ध्वा तत्तभ्यात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ओम तत्सदित् श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे कर्मयोगो नाम तृतीयो अध्यायः। ओम चतुर्थ अध्याय श्री परमात्मने नमः। श्री भगवान उवाच इमं विवस्वते योगं प्रोक्तवानः अव्ययम् विश्वामनवे प्राह मुनिरिक्ष्वाकवे ब्रवीत् एवं परंपरा प्राप्तामेकं राजर्षयो विदु सकालिनेहमता योगो नष्ट परन्तप स एवायं मया तेग योगा प्रोक्ता पुरातन भक्तोऽसि मे सखा चेति रहस्यं भेददुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वत कथमेतद्विजानीयाम् त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्त परन्तप अजोऽपि सन्न्यवयात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यमेवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्मं नेति मामेति सोऽर्जुन वीतराग भयक्रोध मन्मया मामुपाश्रितः भावो ज्ञानतपसा भूता मद्भावमागतः ये यथा मां प्रपद्यन्ते तास्तथैव भजाम्यहम् मम वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षतः कर्मणां सिद्धिं
यजन्त इह देवता क्षिप्रम हि मानुषे लोके सिद्धिर्भवति कर्मज चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभाग स तस्य कर्तारमपि मां विद्यत् कर्तारमपि न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां यो विजानाति कर्मभिन्नश्च बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मेव तस्मात् त्वं पूर्वे पूर्वतरं कृतम् किं कर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो वापि बोधव्यं च विकर्मणा कर्मणश्च बोधव्यं गहना कर्मणो गति कर्मण्यकर्म च यः पश्येत् कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत् यश्च सर्वे समारम्भा कामसङ्कल्पवर्जिता ज्ञानाग्निदग्धकर्माणं तमाहुः पंडितं बुधा त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रय कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति स निराशीर्यच्चित्तात्मा त्यक्तसर्व अपरिग्रह शारीरं केवलं कर्म कुर्वन्नाप्नोति किल विषम् यद्यक्षलाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धावसिद्धो च कृत्वापि न निबध्यते गत्सङ्गस्य मुक्तस्य ज्ञानवस्थितचेतसः यज्ञयाचरता कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविर्ब्रह्माग्नो ब्रह्मणाहुतं ब्रह्मेव तेन गन्तव्यं ब्रह्मकर्म समाधिना देवमेवापरे यज्ञं योगिनं पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्यति श्रोतादीनि इन्द्रियाणि अन्ये तैर्माग्निषु जुह्वति शब्दादीनि विषयान् अन्य इन्द्रियाग्निषु जुह्वति सर्वाणि इन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयम योग्याग्नो जुह्वति ज्ञानदीपिते द्रव्ययज्ञस्तपोयज्ञ योगयज्ञस्तथा परे स्वाध्याय ज्ञानयज्ञस्य यतया संस्कृतिवतः अपाने जुह्यति प्राणं प्राणे अपानं तथा परे प्राणपानागतिरुद्ध्वा प्राणायामपरायणः अपरे नियताहार प्राणान् प्राणेषु जुह्यति सर्वेऽप्येति यज्ञविदो यज्ञचपितकल्मषा यज्ञशिष्टामृतो भुजो यान्ति ब्रह्म सनातनम् नायं लोकोऽयज्ञस्य कुतोऽन्यः कुरु सत्तम एवं बहुविधा यज्ञा तथा ब्राह्मणो मुखे कर्मजान् वर्धितान् सर्वानेवं ज्ञात्वा विमुच्यसे श्रेयान् द्रव्यमयाद्य ज्ञानयज्ञ परन्तप सर्वकर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदिक्चिन्तिते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहमेवं यास्यसि पाण्डव येन भूतान्यशेषेण दक्षस्यात् मन्यतो मयि अपि चेदसि पापेभ्यः सर्वेभ्यो पापकृत्तमः सर्वज्ञानप्लवेनैव वृजनं सन्तरिष्यसि यते दासी समृतोऽग्नि भस्मसात् कुरुतेऽर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमेव विद्यते तत्स्वयं संसिद्धा कालेनात्मनि विन्दति श्रद्धावा लभते ज्ञानं तत्परा संहितेन्द्रिय ज्ञानलब्ध्वा परं शान्ति माचिरेणाधिगच्छति अज्ञश्चाश्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मना योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्न संशयम् आत्मवन्तं च न कर्माणि निबध्नन्ति धनञ्जय तस्माद् ज्ञानसम्भूतं
रस्तं ज्ञानिसेनात्मना चित्तेन संशयं योग तिष्ठोत्तिष्ठ भारत। ओम तत्सत् श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे ज्ञान कर्म संन्यास योग नाम चतुर्थ अध्यायः। अथ पंचमो अध्यायः। अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च संससि यच्छेयम् एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। संन्यासः कर्मयोगस्य भगवान् उवाच संन्यासः कर्मयोगस्य निश्चयकरावुभौ तयोस्तु कर्मसन्न्यासः कर्मयोगो विशिष्यते। येऽयं स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहु सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगो पृथग् बाला प्रवदन्ति न पण्डिता एकमवाप्सितः सम्यक् वयो विन्दते फलम्। यत्साङ्ख्यं प्राप्यते स्थानं तद्योगैरेपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो सुखमाप्तो योगतः योगयुक्तो मुनिर्ब्रह्म नाचिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रिय सर्वभूतात्मभूतात्मा कर्वन्नपि न लिप्यते। नैवं किञ्चित् करोमीति युक्तो मन्यते तत्त्ववित्। पश्य श्रवणन् स्पृशन् जिघ्रास्नन् गच्छन् स्वपश्वन् प्रलविसृजन् ग्रहण विष्टिनन्निवि इन्द्रियाणीन्द्रियार्थेषु वर्तन्ते इति धारयन्। ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मं पत्रपिवाम्बसा। कायेन मनसा बुद्ध्या केवलेन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वा मशुद्धये। युक्ता कर्म फलं त्यक्त्वा शान्तिमाप्नोति नष्ट किम् अयुक्ता कामकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा सन्न्यस्ते सुखं वसि नवद्वारे पुरे देहि नैव कुर्वन् कारयन्। न कर्तव्यं न कर्माणि लोकस्य सृजति प्रभो न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। नादते कस्यचित् पापं न चैव सकृतं विभु अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तु तज्ज्ञानं तेषां नासीतमात्मनः तेषामादित्वज्ञानं प्रकाशयति तत्परम्। तद्बुद्धस्थितात्मानं स्वस्ति निष्ठास्तत्परायण गच्छन्ति पुनरावृत्तिं ज्ञाननिर्धूतकल्मषा। विद्या विनय संपन्ने ब्राह्मणे गव्यस्तने तुनि चैव स्वपाके च पंडिता समदर्शिनः। एहेव तैर्जितं सर्गो येषां चाम्ये स्थितं मनः निर्दोषं हि समः ब्रह्मं तस्मात् ब्रह्मणि ते स्थितः। न प्रहस्येत् प्रियं प्राप्य नोदिजित् प्राप्य च प्रियं स्थिरबुद्धिर्सम्मूढ ब्रह्मणि स्थितः। ब्रह्मस्पर्शे सक्तात्मा विदन् यात्मानि तस्य सुखं स ब्रह्मयोगयुक्तात्मा सुखं क्षयमश्नुते। ये हि संस्पृशजा भोगा सुखयो न एव ते आद्यन्त्वन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हि वय सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधात् भवं वेगं स युक्तः स सुखी नरः। योऽन्तसुखोऽन्तरात्मा तथा ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽपि गच्छति। लभन्ते ब्रह्मनिर्वाणं विषया क्षीणकल्मषा चिन्तेदायतात्मानं सर्वभूतहिते रतः। कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम्। स्पर्शान् कृत्वा बहिर्वाच्यं चैवान्तरे भुव प्राणपानो समो कृत्वा नासाभ्यन्तचारिणो ये यतेन्द्रमनोबुद्धि मुनिर्मोक्षपरायण
विगते विगतेच्छा भय क्रोधौ यः सदा मुक्त एव स भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमिच्छति। ओम तत्सत श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्ण अर्जुन संवादे कर्म संन्यास योग नाम पंचमो अध्यायः। अथ षष्ठो अध्यायः। श्री भगवान उवाच अनाश्रितं कर्म फलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च निरग्निर्चाक्रिय यम सन्न्यासमिति प्राहुर्योगं तविद्धि पाण्डव न यसन तत्संकल्पो योगी भवति कश्चन आरुरोक्षो मुनिर्योगं कर्म कारणमुच्यते योगरूढस्य तस्यैव समकारणमुच्यते यदा हि नैन्द्रियार्थेषु न कर्मत्वन् सज्जते सर्वसंकल्पसन्न्यासी योगरूढास्तदुच्यते उद्वेरादात्मनात्मानं नात्मानमवसादयेत् आत्मैव आत्मनो बन्धुः तात्मैव रिपुरात्मनः बन्धुरात्मा मनस्तस्य येनात्मे वात्मना जितः अनात्मा मनस्तु सत्तत्वे वर्ते तात्मेव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्ण सुख दुःखेषु तथा मानापमानयोः ज्ञान विज्ञान तृप्तात्मा कूटस्थो विचितेन्द्रिय युक्त इत्युच्यते योगी समलोष्टास्म काञ्चन सुहन्मित्रायुदासीन मध्यस्त्वदृश्य बन्धुष साधुष्वपि च पापेषु सम्बुद्धि विशिष्यते योगी युञ्जीत तत्मात्मानं रहसि स्थितः एकाकी यच्चित्तात्मा निराशीर परिग्रह शुचो देशे प्रतिष्ठाप्य स्थिरमासनमात्मना नातु युच्छित नाति नीचं चेलाजिनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रिया उपविश्यासने युञ्जात् उद्योगमात्मविशुद्धये समाकायासिरुग्रीवं धारयन्नचलस्थिरं सम्प्रेक्ष्य नासिकाग्रं त्वं दिशश्चानवलोकयन् प्रसन्तात्मा विगताभिः ब्रह्मचारीव्रते स्थितः मनः संयम्य युक्ता आसीत् मत्परः युञ्जनेवं तदात्मानं योगी नियतमानसः शान्तिं निर्वाण परमां मत्संस्थामधिगच्छति नात्यस्नतस्तु योगो अस्ति न चैकान्तमस्नतः न चाति स्वप्नशीलस्य जागृतो नैव च अर्जुन युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनीतं चित्तमात्मा मन्येवावतिष्ठते निःस्पृहं सर्वकामेभ्यो युक्ता इत्युच्यते तदा यथा दीपो निवातस्थो निङ्गते सोपमा स्मृता योगिनो यच्चित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं विरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत् दुर्बुद्धिग्राहमतीन्द्रियं वेति यत्र न चैवायं स्थितचलति तत्त्वतः यं लब्ध्वा च परं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्याद् दुःखसंयोगवियोगं योगसंज्ञितं स निश्चयेन योक्तव्यो योगनिर्वण्यचेतसः संकल्प भवान् कामात् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैः रूपरमेतबुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलं स्थिरं ततस्ततो नियमेत् तदात्मन्येव वशं नयेत् प्रशान्तमनसंवेनं योगिनं सुखमुत्तमम् उपेति शान्तरजसं ब्रह्मभूतकल्मषं युञ्जनेवं तदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्श मत्यन्तः सुखमश्नुते
सर्वभूतात्ममात्मानं सर्वभूतानि चात्मनि इच्छते योगयुक्तात्मा सर्वत्र समदर्शन यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजन्ते कत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन तस्यां न पश्यामि चञ्चलत्वास्थितं स्थिराम् चञ्चलं हि मनः कृष्ण प्रमादी बलभद्रडं तस्याहं निग्रहं मन्ये वायोरिपसुदुष्करम् असंशयं भगवान् उवाच असंशयं महाबाहो मनोदुर्निग्रहचलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते संशयात् असंयत्मना योगो दुष्प्राप इति मे मति वशयात्मना तु यतता शक्यो वाप्तुमुपायत अर्जुन उवाच अयति सद्योपेतो योगो चञ्चलितमानस अप्राप्य योग संसिद्धि काम गतिं कृष्ण गच्छति कञ्चिन्नो भय विभ्रष्ट छिन्ना भ्रम विनश्यति अप्रतिष्ठतो महाबाहो विमूढो ब्रह्मणः पथि एतन्मे संशयं कृष्ण चेतो मर्हस्य शेषतः तदन्यं संशयास्यस्य हेता नापि पद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् स्थित्वा शाश्वती समा शुचिनां श्रीमतां गृहे योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्वि दुर्लभतरं लोके जन्म यदीदृशम् तत्तं ता बुद्धिसंयोगं लभते पार्वदेहिकं यतते च ततो भूय संसिद्धौ कुरुनन्दन पूर्वाभ्यासेन तेनेव ह्यते एव सोऽपि स जिज्ञासुरपि योगश्च शब्दब्रह्माति वर्तते प्रयत्नात् मानस्तु योगी संशुद्धि किल्बिष अनेक जन्म संस्थित ततो याति परां गतिम् तपस्वी अभ्यधिको योगी ज्ञानिभ्योऽपि मतोऽधिक कर्मभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनापि सर्वेषां मदगीतान्तरात्मना श्रद्धावान् भजते यो मां समे युक्तमो मतः ओम तस्य श्रीमद्भगवद्गीता उपनिषत् ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे आत्मसंयम योगो नाम षष्ठो अध्यायः। ओम श्री परमात्मने नमः। सप्तमो अध्यायः। श्री भगवान् उवाच मया सक्तमनः पार्थ योगं युञ्जन्मदाश्रय असंशयं समग्रं मा यथा ज्ञास्यसि तत्क्षणो ज्ञानं तेऽहं सविज्ञानविदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोत्मन् ज्ञातव्यं विशिष्यते मनुष्याणां सहस्रेषु कश्चित् तदति सिद्धय यततामपि सिद्धानां कश्चिन् मां वेति तत्त्वतः भूमेरापो नलो वायु खं मनो बुद्धिरेव च अहङ्कारम् इति यं मे भिन्ना प्रकृति अष्टधा अपरेमितस्मन्यां प्रकृति विद्धि मे पराम् जीवभूतां महाबाहु तेदं धार्यते जगत् एतोद्योनि भूतानि सर्वाणीत्युपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोत श्रोत्रे मणिगणा इव रसोऽहमपि सुकौन्तेय प्रभासस्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दखे पौरुषं निषु पुण्यो गन्धः पृथिव्यं च तेजश्चास्मि विभावसो जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिर्मतामस्मि तेजस्तेजस्वनामहम् बलं बलवतां चाहं कामरागाविवर्जितं धर्माविरुद्धभूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजस्ता तमसश्च ये
मत्ता एव तितान् वद्धि न त्वं तेषु ते मयि त्रिभिर्गुणभयो गुणमये भावेरभि सर्वमिदं जगत् मोहितं न विजानाति मामेभ्यः परमव्ययम् देवी हे सा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमा मायया अपहृत ज्ञाना आसुरं भावमाश्रित चतुर्विधा भजन्ते मां जना सुकृतिनो अर्जुन आर्तो जिज्ञासुहर्तार्थे ज्ञानी च भरतर्षभ येषां ज्ञाने नित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनो अत्यर्थमहं स च मम प्रिय उदरा सर्व एवेते ज्ञानी त्वात्ममेव मे मतम् अस्थितः स युक्तात्मा मामेवानुत्तमां गतिं बहुनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेव सर्वमिति स महात्मा सुदुर्लभः कामस्ते अपहत ज्ञाना प्रपद्यन्ते अन्यदेवता तं तं नियममास्ताय प्रकृत्या नियता स्वया यो यो यां यां तनुं भक्तं श्रद्धयामर्तुमिच्छति तस्य तस्य चलां श्रद्धा तामेव विदधाम्यहम् स तया श्रद्धया युक्तस्य आराधनमहि मीयते लभते च तथा कामान् मयैवावीतान्वितान् अन्तवत्तु फलं तेषां तद्वत् अल्पमेधसां देवानदेव यजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्ना मन्यन्ते मां बुद्धय परं भावमजानन्तो ममाव्यक्तमनुत्तमम् नाहं प्रकाश सर्वस्य योगमाया समावृता मूढोऽयं न विजानाति लोको मामज अव्ययं वेदाः समतीतानि वर्तमानानि च अर्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छादेशसमुत्थेन गन्धमोहेन भारत सर्वभूतानि सम्मोह सर्गे यान्ति परन्तप एतात्वन्तगतं पापं जनानां पुण्यकर्मणां ते त्वन्दमोहनिर्मुक्ता भजन्ते मा दृढव्रता जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तदुत्कृष्टं मध्यात्मं कर्म चाखिलं साधिभूतादिदेवं मा साधियज्ञं च ये विदु प्रयाणे कालेऽपि च मां ते विदुर्युक्तये चेतसः ओम तत्सत् श्रीमद्भगवद्गीता उपनिषद ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे नाम सप्तमो अध्यायः अथ अष्टमो अध्यायः श्री परमात्मने नमः अर्जुन उवाच किं तद्ब्रह्मं किमाध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्ता मादिदेव किमुच्यते अधियज्ञं कथं कोत्र हेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयो अतिनियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावो अध्यात्ममुच्यते भूतभावोत्करो विसर्ग कर्म संजिता अधिभूतं चरो भाव पुरुषाचादिदेवतम् अधियज्ञोऽहमेवात्र देहे देहभृताम्बर अन्तकाले च मामेव स्मरन्मुक्ता कलेवरं यः प्रयाति समद्भावं याति नास्ति यत्र संशय यं यं वापि स्मरन्भावं त्यजन्ते कलेवरं तं तमेवेति कौन्तेय तदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धि मामवशिष्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पर्ता अर्थानुचिन्तयन् कविं पुराणमनुशासितारा मनोरणीया समुनस्तमिर्मरेद्य सर्वस्य दाता समचिन्त्यरूपा मादित्यवर्णं तमसा परस्तात् प्रयाणकाले मनसा चलेन मत्ता युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमाविश्य सम्यक् सतं परं पुरुषमुपेति दिव्यम् यदक्षरं वेदविदो वदन्ति यदन्ति यद्यत्तयो वीतरागा यद्यक्षन्तो ब्रह्मचर्यं चरन्ति तत्ते पथं सङ्ग्रहे प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्यान्धयात्मना प्राणमास्थितो योगधारणम् ओमेताक्षरं ब्रह्म प्यार मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् अर्जुन उवाच अनन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभं पार्थ नित्ययुक्तश्च योगिना मामुपेत्य पुनर्जन्म दुःखालयमास्वतं नाप्नुवन्ति महात्मानं संसिद्धि परमां गताम्
आ ब्रह्म भुवनां लोका पुनरावर्तिनो अर्जुन मामुपैत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुग पर्यंत अर्ध ब्रह्मणो विदु रात्रियुग सहस्रांत एव रात्रो विदु जना अव्यक्ता अव्यक्ताद अव्यक्तय सर्वा प्रव्यंत हरागमे रात्र्यागमे प्रलीयन्ते तत्रे वाप्य संयुगे भूतग्राम सहेवायं भूत्वा भूत्वा प्रलीयते रात्यागमेव स पार्थ प्रभवत्या हरागमे परस्तस्मात् भावोऽन्यो व्यक्तो व्यक्ता सनातन यः स सर्वेषु भूतेषु नश्यतु न विनश्यति अव्यक्तोऽक्षर इत्यक्तो स्माहु परमां गतिं यः प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परं पार्थ व्यक्ता लभ्यस्य वन्यया यस्यान्तस्तानि भूतानि येन सर्वमिदं तमं यत्र काले त्वनावृत्ति महावृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्ल षण्मासा उत्तरायणं तत्र प्रयात गच्छन्ति ब्रह्म ब्रह्मविदो जना सोमो रात्रिस्तथा कृष्ण षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णे गति वेति जगतः शाश्वते मत एकया यत् नावृत्ति मन्यया वर्तते पुनः नैते सति पार्थ जान योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्य फलं प्रदिष्टम् अत्येति तत् सर्वमिदं विदित्वा योगिं परं स्थानमुपेति चाद्यम् ओम तत्सत् श्रीमद्भगवद्गीता उपनिषदो ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे अक्षर ब्रह्म नाम अष्टमो अध्यायः श्री परमात्मने नमः नमो अध्यायः श्री भगवान् उवाच इदं तु मे गुह्यतं प्रवक्ष्यामहे सूयवे ज्ञान विज्ञान सहितं यज्ञात्वा मोक्षसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुम् अव्ययम् अश्रद्धाना पुरुषा धर्मस्य परन्तप अप्राप्य मां निवर्तन्ते मृत्यु संसारवर्त्मनि मया तद्मिदं सर्वं जगतः व्यक्तमूर्तिना मतस्थानि सर्वभूतानि न चाहं तैस्तुवस्थितः न च मतस्थानि भूतानि पश्य मे योगमेश्वरम् भूतभिन्न च भूतस्थो ममात्मा भूतभावना यथा चास्थितो नित्यं वायु सर्वतगो महान् तथा सर्वाणि भूतानि मत्तानित्युपपदारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादो विसृजाज्यमं प्रकृति स्वामवस्तभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृष्णं भवतं प्रकृते वसात् न च मां तानि कर्माणि निवेदन्ति धनञ्जय उदासीनवदासीन मस्तक तेषु कर्मसु मयाध्यक्षेण प्रकृति सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्भिः परिवर्तते अवजानन्ति मां मूढा मानुषं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरं भोगासामोघकर्माणो भोगज्ञानाविचेतुष राक्षसी मातुरीं चैव प्रकृतिं मोहिनीं श्रिता वर्तमानस्तु मां पार्था देवीं प्रकृतिमाश्रिता भजन्ते अन्यमनसो ध्यात्वा भूतादि अव्ययम् सततं कीर्तयन्तो मां यत्यञ्चित् दृढव्रता नमस्तस्य मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं कर्तुरहं यज्ञं स्वधा मह औषधं मन्त्रो अहमेवाज्य मह अग्निरहमृतम् पिताहमस्य जगतो माता धाता पितामह वेद्यं पवित्रोंकारं शिक्षामि यजुरेव च गतिर्भर्ता प्रभु साक्षी निवासा शरणं त्वत् प्रभव प्रलयस्थानं निधानं बीज अव्ययम् तपाम्यहं महं वर्षं निग्रहमृत्युजामि च अमृतं चैव मृत्युश्च तत्सच्चामम अर्जुन त्रैविद्या मा सोमपापूत पापा यज्ञे दृष्ट्वा स्वगतिं स्वर्गगतिं पातयन्ते ते पुण्यमासाद्य सुरेन्द्रलोका मश्नन्ति दिव्यान् दिवि देवभोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं
क्षीणे पुण्ये मत्तलोकं विसन्ति एवं त्रिधर्म मनुप्रपन्ना गतागतं काम कामा लभन्ते अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषा नित्याभियुक्तानां योगक्षेमं वहाम्यहम् ये अप्यन्यदेवता भक्ता भजन्ते श्रद्धयान्विता ते अपि मामेव कौन्तेयं यजन्ता अविधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मां विजानन्ति तत्त्वेन तस्यवन्ति ते यान्ति देववता देवान् पितृयान्ति पितृवता भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्या प्रहत्मस्नामि प्रेतात्मनः यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् सुवासु फलेरेवं मोक्षसे कर्मबन्धने संन्यासयोगयुक्तात्मा विमुक्तो मा भूपश्यसि समोहं सर्वभूतेषु न मे दृश्यते न प्रिया ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुधराचारो भजते माम् अन्यभाक् साधुरेव तमन्तव्य सम्यग् व्यवस्थितो हि सः क्षिप्रं भवति धर्मात्मा तत्त्वं शान्ति निगच्छति कौन्तेय प्रतिजानीहि तमे भक्तः प्रणश्यति मां हिं पार्थवृताश्रिता येऽपि स्युः पापयोनयः स्त्रियो वैश्या तथा शूद्रो तेऽपि यान्ति परां गतिम् किं पुनर्ब्रह्माणा पुण्या भक्ता राजस्वय तदा अनित्यं सुखं लोकमिमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु माम वैश्यसु युक्तेव महात्मानं मत्परायणम् ओम तस्य श्रीमद्भगवद्गीता ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे राजविद्या राजगुह्य योगो नाम नवमो अध्यायः अथ श्री दशमो अध्याय ओम परमात्मने नमः श्री भगवान उवाच भूय एव महाबाहु शृणु मे परमं वच यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्येय न मे विदुषुर्गणा प्रभं न महर्षय अहमादिरिहि देवानां महर्षीणां च सर्वतः यो मां जमनादिं च वेत्ति लोकमहेश्वरम् अस्तमूढसमर्थेषु सर्वपापे प्रमुच्यते बुद्धिर्ज्ञानसम्मोहः क्षमा सत्यं दमः समः सुखदुःखं भवो भयं च भयमेव च अहिंसा समता तुष्टि तपोदानं यशो यशः भवन्ति भावभूतानां मत्ता एव पृथग्वदा महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता एता लोक इमा प्रजा एतां विभूतियोगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पयेन योगेन युज्यते नात्र संशय अहं सर्वस्व प्रभवो मत्तः सर्वप्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विता मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन माम् उपयान्ति ते तेषामेव अनुकम्पार्थ महाज्ञानजं तमः नाशयात्मात्मभावस्तु ज्ञानदीपेन भास्वता अर्जुन उवाच परब्रह्म परं धामं पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम् आहुस्त्वामृतयः सर्वे देवर्षि नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतद्धितं मन्ये यन्मां वदसि केशव नहि ते भगवन् व्यक्तिं विदुर्देवा न दानव स्वयमेवात्मनात्मानं वेत्त त्वं पुरुषोत्तम भूतभावन् भूतेश देवदेव जगत्पते वक्तुर्महर्षशेषेण दिव्यात्मविभूतया याभिः विभूतिभिः लोका इमाः त्वं व्याप्य तिष्ठसि कथं विद्यामहं योगे त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मानो योगं विभूति च जनार्दन भूयं कथयं तृप्तिः श्रवणं नास्ति मे मृतम् श्रीभगवान् उवाच अन्तः ते कथयिष्यामि दिव्यात्मविभूतय प्राधान्यता कुरु श्रेष्ठ नास्ति यन्तो विस्तरश्च मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादश्च मध्यं च भूतानामनन्त एव च
आदित्यानामहं विष्णु ज्योतिषां रविरंशुमान् मरीचि मरुतामस्मि नक्षत्राणां महंससि वेदानां सामवेदोऽस्मि देवानामस्मि वासव इन्द्रियाणां मनश्चास्मि भूतानास्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषु यक्षरक्षसां वसूनां पावकाश्चास्मि मेरुशिखरिणामहं पुरोधसां च मुख्यं वां सिद्धि पार्थ बृहस्पतिं तेनानीनामहं स्कन्दः सरसादस्मि सागर महर्षीणां भृगुरहं गृहमस्मि ममक्षरं यज्ञानां जपयोग्योऽस्मि स्थावराणां हिमालय अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारद गन्धर्वाणां चित्ररथ सिद्धानां कपिलो मुनि उच्चे श्रवस्मानं विद्धि मामृतो उद्धवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजन्नश्चास्मि कन्दर्प सर्पाणामस्मि वासुकी अनन्तश्चास्मि नागानां वरुणो यादसामहं पित्राणामर्यमं चास्मि यमसंयतामहं संयमतामहं प्रह्लादाश्चास्मि दैत्यानां कलयतामहं मृगाणां च मृगेन्द्रोऽयं वेनतेयश्च पक्षिणां पवनं पवतामस्मि रामशस्त्रभृतामहं गजानां मकरश्चास्मि स्रोतसास्मि जाह्नवी सर्गाणां मन्दिरन्तश्च मध्यं चैवाहमर्जुनम् अध्यात्मविद्या विद्यानां बाधा प्रबुद्धतामहम् अक्षराणाम् अकारोऽस्मि गन्धसमासिकस्य च अहमेवाक्षयो कालो धाताहं विश्वतो मुखः मृत्यु सर्वरश्चाप्मुद्धवश्च भविष्यताम् कीर्ति श्रीवाक्यनारीणां स्मृतिमेधादिति क्षमा बृहत्साम तथा साम्नां गायत्रीं छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकर धूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यस्तोऽस्मि सत्त्वं सत्त्ववतामहं वृष्णीनां वासुदेवस्मि पाण्डवानां धनञ्जय मुनीनामप्यहं व्यासं कवीनामुसना कवि दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवावस्मि गुह्यानां ज्ञानं ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तहमर्जुनं न तदस्ति विना यस्मा मया भूतं चराचरं नान्तोऽस्मि मम दिव्यानां विभूतीनां परन्तप एषा तद्विसतो प्रोक्तो विभूते विस्तरो मया यत् विभूतिमत्सत्त्वं श्री दुर्जितमेव वा तत्त्वदेवावगच्छत्वं मम तेजो संभवम् अथवा बहुनेतेनां किं ज्ञातेन तव अर्जुन विष्टया भयम् इदं कृष्णं वेकान्तेन स्थितो जगत् ओं तत्सत् श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे नाम 10मो अध्यायः अथ एकादशो अध्यायः अर्जुन उवाच मद अनुग्रहाय परमं गुह्य अध्यात्मसंहितं यत्त्वयुक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्यो हि भूतानां श्रुतो विस्तरशो मया त्वत्ता कमलपत्राक्ष महात्म्यमपि चाव्ययम् एवमेतत्त्वमात्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपमैश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मनव्ययम् श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशो अथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्या वसन् रुद्रानश्विनो मरुतस्तथा औन्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत एकस्तं जगत्कृष्णं पश्याद सचराचरं महदेहे गुणाकेश यच्चान्य द्रष्टुमिच्छसि न तु मां शक्यते द्रष्टुं मनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षु पश्य मे योगमैश्वरम् संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरि दर्शयामास भारताय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम्
दिव्यानेको ददायुधम् दिव्यमाल्याम्बरं धरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देव अनन्तं विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युत्थिता यदि भासदृशी सा स्यात् मया तस्य महात्मना तत्रैकस्थं जगत्कृष्णं प्रविभक्तन्मनेकदा अपश्य देवदेवस्य शरीरे पाण्डवस्तदा तथा स विस्मयाविष्टो हृष्टरोमो धनञ्जय प्रणम्य शिरसा देवं कृताञ्जलिर्भाषत पश्य अर्जुन उवाच पश्यामि देवास्तव देवदेहे सर्वास्तथा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थ वृष्टिश्च सर्वानुरङ्गाश्च दिव्यान् अनेकबाहुधरभक्तनेत्रं पश्यामि त्वां सर्व अनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वरविश्वरूप किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां सुनिरीक्ष्य समन्ता दीप्तानलाख्याधुतिं प्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमश्च विश्वं परमं निधानं तमव्यय शाश्वतधर्मगुप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्य मनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुतास्तभक्तं स्वतेजसा विश्वमिदं तपन्तम् गावा पृथिव्यो मदन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वा दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रवर्तितं महात्मम् अमीहि त्वां सुरसङ्गा विशन्ति ये तद्विधा प्राञ्जलयो गृह्णन्ति स्वस्ति तु युक्ता महर्षि सिद्धिसङ्गा सुवन्ति त्वां स्तुतोभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्या विश्वे अश्विनो मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्गा वीक्षन्ति त्वां विस्मताश्चैव सर्वे रूपं महते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरूपादं बहुधरं बहुदष्टकरालं दृष्ट्वा लोकं प्रविष्टास्ततामहं नभास्पृशं दीप्तमनेकवर्णं व्यक्ताननं दीप्तविशाल नेत्रं दृष्ट्वा हि त्वां प्रवृत्तान्तरात्मा इतिं न विन्दामि समं च विष्णो दृष्टं करालानि च ते मुखानि दृष्टेव काला नलसन्निभानि दिशो न जाने न लभेन शर्म प्रसीद देवे जगन्निवास अमी च त्वां धृष्ट राष्ट्रस्य पुत्रा सर्वे सहेवाप निपालसङ्गे भीष्मो द्रोण सूतपुत्रस्तथासो सहस्मादीयरेऽपि योधमुख्ये वक्त्राणि ते त्वरमाणा विशन्ति दृष्टा करालानि भयानकानि एतद्विलग्ना दशान्तरेषु तद्दृश्य चूर्णे नैऋतं माङ्गे यथा नदीनां बहवो अम्बुवेगा समुद्रमेवा विमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राण्य ज्वलन्ति यथा यथा प्रदीप्तं ज्वलन् पतङ्गा विशन्ति नाशाय समद्रवेगा तथैव नाशाय विशन्ति लोका तवापि वक्त्राणि समद्रवेगा लेली जैसे ग्रसमाना समन्ता तल्लोक समग्रा वदन्ज्वलद्धि तेजोभिरापूर्य जगत्समग्रं भास्वा भवोग्रा प्रतिपन्ति विष्णु आख्यायि मे को भवा अनुग्रहरूप नमस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवर्धो लोकान् समाहर्तुमिह प्रवृत्त ऋतेऽपि त्वां न भविष्यन्ति सर्वे व्यवस्थिता प्रत्यनिकेशयोधा तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुक्ष्वयं राज्यसमृद्धं मयेवेते निहता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथा अन्यानि योधवीरान् मया हतास्व
यही मावितिष्ठा यद्वस्वजेताचिरणे सपत्नान्। संजय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिवेपमान किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीत भीत प्रणम्य। अर्जुन उवाच स्थाने ऋषिकेशे त्वं प्रकृत्या जगत्प्रहर्षन्तनुरज्यते च रक्षासि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति ससिद्धसङ्गा। कस्माच्च ते नमेर्महात्मन् गरीयसे ब्राह्मणो अप्यादिकर्ते अनन्तदेवेश जगन्निवास त्वमक्षरं तत्परं यत् तमादिदेवं पुरुषः पुराण सममस्य विश्वस्य परं निधानं वेत्यासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुर्यमो अग्निवरुणः शशाङ्क प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वं पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादत् पृष्ठतस्ते नमस्तस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोति ततोऽसि सर्व सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चावहासार्थमत् सत्कृतोऽसि विहारशय्यासनभोजनेषु एकोऽत्वाप्युच्युत तत्समक्षं तक्षामये त्वामह मम प्रमेयम्। पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गरीयान् न त्वत्समोऽस्य व्यधिकः कुतन्यो लोकत्रयेऽप्यपति पतिं प्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वा पितेव पुत्रस्य प्रियं प्रियाहेष देव सोढुम् अदृष्टपूर्वं कथितोऽस्मि भयेन च प्रवृत्तं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास। किरीटिनं गदिनं चक्रहस्त भिक्षामि त्वां दृष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रभावो भव विश्वमूर्ते। श्रीभगवानुवाच मया प्रसन्नेव तवार्जुनेदं रूपं परं दर्शिमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं जन्मे तदन्येन दृष्टपूर्वम् न वेदयज्ञा अध्ययनेन न दाने न च क्रियाभिर्तपोभिरुग्रे एवं रूपं शक्य अहं निलोके दृष्टुं तदन्येन पुरप्रवीर माते व्यथा मा स विमूढभाव दृष्ट्वा रूपं घोरमिद्रमेदं व्यपेतभिप्रीत मना पुनस्त्वं तदेव मे रूपमिदं प्रपश्य। संजय उवाच इत्यर्जुनं वासुदेवस्तु भक्त्वा स्वकं रूप दर्शयामास भूय आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य बृहन्महात्मा। अर्जुन उवाच दृष्टवेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्त सचेता प्रकृतिं गता। श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणा नाहं वेदेन तपसा न दानेन त्यज्यया शक्यम् एवं विदो दृष्टं दृष्टवानसि मां यथा भक्त्या त्वया शक्य अहमेवं विदोऽर्जुन ज्ञातं दृष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्मन् मत्परमो मद्भक्ता सङ्गवर्जित निर्वैरं सर्वभूतेषु यः स मामेति पाण्डव। ओम तत्सत् श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे विश्वरूप दर्शन योग नाम एकादशो अध्याय अथ द्वादशो अध्याय। अर्जुन उवाच एवं सततयुक्ता वे भक्ता संपरिवासते ये चाप्यक्षरभक्तं तेषां के योगवित्तमा मय्याविष्टमनो ये मां नित्ययुक्ता उपासते सद्यया पर्योपेतास्ते मे युक्ततमा मता ये त्वक्षरं निर्देशं व्यक्तं पर्युपासते सर्वत्कं चिन्त्यं च कूटस्थं मचलं ध्रुवं
सन्नियमिन्द्रियग्रामं सर्वत्र समबुद्धय ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषां व्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देवद्भिर्वाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अनन्यनेव योगेन मां ध्यायन्तो उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि च नाचिरात् पार्थ मय्यावेशिते चेतसाम् मय्येव मन आदस्व मयि बुद्धिं निवेशय निवसस्य मय्येव ऊर्ध्वं न संशय अथ चित्तं समाधातुं न शक्नोति मयि स्थिरम् अभ्यासयोगेन ततो मामि प्राप्तुं धनञ्जय अभ्यासयेऽप्य समर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिं वाप्स्यसि अतेदप्यशक्तोऽसि कर्तुं मद्योगमाश्रित सर्वकर्म फलत्यागं ततः कुरु यथात्मवान् श्रेयं हि ज्ञान अभ्यास ज्ञानात् अध्ययन विशिष्यते ध्यानात् कर्म फलत्याग त्यागागाञ्चेन्द्रियन्तरम् अद्वेषा सर्वभूतानां मैत्रा करुण एव च निर्ममो निरङ्कारः समदुःखः सुखः च मे सन्तुष्टः सततं योगी यतात्मा दृढनिश्चय मय्यर्पितमनो बुद्धियो मद्भक्तः स मे प्रियः यस्मान् दुजिते लोको लोकानो दुजिते च यः हर्षामर्थभयोद्वेगः मुक्तो यतः च मे प्रियः अनपेक्षः सुचिर्दक्षः उदासीनो गतवितः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न स्थिति न द्वेष्टि न शोचति न कांक्षति शुभाशुभ परित्यागी भक्ति मान्य समे प्रिय समशत्रौ च मित्रे च तथा मानापमानयो शीतोष्ण सुख दुःखेषु समासंग विवर्जित तुल्य निंदा स्तुतिमानि संतुष्टो येन केनचित् अनिकेत स्थिरमति भक्तिमान मे प्रियो नर ये तो धर्मामृतम विदम यथोक्तम परिभाषते श्रद्धाना मत परमा भक्तास्ते अति मे प्रिय ओम तत्सत् श्रीमद्भगवद्गीता सुपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्ण अर्जुन भक्ति योग नाम द्वादशो अध्याय अथ त्रयोदशो अध्याय श्री भगवान उवाच इदं शरीरं कौन्तेय चेत्रमित्यं विधीयते इत्यदो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः क्षेत्रज्ञं चापि मां विद्धिं सर्वक्षेत्रेषु भारत क्षेत्रज्ञयो ज्ञानं यज्ञानं मतं मम तच्क्षेत्रं यच्च यादृक्ष यत्कारी यतश्च यत् तच्च यो यत्प्रभावश्च तत्समासेन मे शृणु विश्वभिः बहुधा गीतं छन्दोभिः विविधे पृथक् ब्रह्मसूत्रपदश्चैव हेतोबद्धे विनिश्चिते महाभूतार्थाहंकारो बुद्धिर्व्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचर इच्छा द्वेष सुखं दुःखं संगाश्चेतनादिति एतत्क्षेत्रं समासेन सविकारमुदाहृतम् अमानित्वं दम्भे त्वं हिंसा चान्तिरार्जवम् आचर्योपासनं शौचं श्रेयामात्मविनिर्गः इन्द्रियार्थेषु वैराग्यम् अहंकार एव च जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम् असक्तिर्न विस्वङ्ग्यं पुत्रदार गृहादिषु नित्यं च समचित्वत् निष्ठानिष्ठोपपत्तिषु मयि चान्ययोगेन भक्तिर्व्यभिचारिणि विविक्तदेशसेवित्वमरति जनसंसदि अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमितिं प्रोक्त अज्ञानं यततोऽन्यथा येयं यत् प्रवक्ष्यामि यज्ञात्वा मत्तमश्नुते अनादिमत्परं ब्रह्मं न सत्नासदुच्यते सर्वथा पाणिपादं तत्सर्वतोऽक्षरशिरोमुखं सर्वथा श्रुतिं मल्लोके सर्वमाविततिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वविच्चेव निर्गुणं गुणमुक्त च बहिरन्तस्य भूतानां चरं चरमेव च सूक्ष्मत्वात् विज्ञेय दूरस्थं चान्तिके चितत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभृतं च यज्ञेयं विष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिस्तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं यदि सर्वस्य विस्तृतम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्ता समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्यानादि उभावपि
विकारांश्च गुणाश्चैव विद्धि प्रकृति संभवान् कार्यकरणकृत्त्वे हेतु प्रकृति उच्यते पुरुषा सुख दुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषा प्रकृति स्थितो हि भुक्ते प्रकृति ज्ञान गुणान् कारणं गुण संगोस्य सत्सद्यो निजन्मसु उपदृष्टानुमन्ता च भर्ता भोक्ता महेश्वर परमात्मेति चापि युक्तो येऽस्मिन् पुरुषः पर य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयो विजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मात्मना अन्ये सांख्येन योगेन कर्मयोगेन चापरे अन्ये तेवमजानन्ता सत्ता एव उपासते तेऽपि चातिरन्त्येव मृत्युं स्तुति परायण यावत् संजायते किंचित् तत्त्वं स्थावरजङ्गमं क्षेत्र क्षेत्रज्ञ संयोगा विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं वनिजस्त्वा वनिष्यन्तं यः पश्यति न यः पश्यति स पश्यति समं पश्यनि सर्वत्र समवस्थिमीश्वरं न हि हिन्नमनात्मानं ततो याति परागतिं प्रकृत्येव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानं कर्तारं स पश्यति यथा भूत पृथग् भावमेकत्वमनुपश्यति तत एव च विस्तारं ब्रह्म समत्पत्यते तदा अनादित्वा निर्गुणात्वा परमात्मा अव्यय शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्याकाशं नोपलिप्यते सर्वात्रावस्थितो देहे तदात्मानोपलिप्यते यथा प्रकाशयत्येकं कृष्णं लोकमिमं रवि क्षेत्रं क्षेत्रे तथा कृष्णं प्रकाशयति भारत क्षेत्र क्षेत्रज्ञो योरे पमन्तरं ज्ञानचक्षुषा भूतप्रकृति मोक्षं च ये वे विदुर्यान्ति ते परम् ओम तत्सत् श्रीमद्भगवद्गीता सुवनस्तु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे क्षेत्र यह क्षेत्रज्ञ विभाग योगो नाम त्रयोदशो अध्यायः अथ चतुर्दश अध्यायः श्री भगवान् उवाच परं भूयं प्रवक्ष्यामि ज्ञानिनां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गता इदं ज्ञानमुपाश्रित्य मम साधम्यमागत सर्गेऽपि नोपजायन्ते प्रलयेन वितन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भददाम्यहं सम्भव सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति तासां ब्रह्म महत्यो निरहं बीजप्रदपिता सत्त्वं रजस्तममिति गुणा प्रकृति संभव निबध्नन्ति महाबाहो देह देहेन अव्ययम् तत्र सत्त्वं निर्मलत्वा प्रकाशकमनामयम् सुखसंगेन बध्नाति ज्ञानसंगेन चानघ रजो रागात्मकं विद्धि तृष्णासंगसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसंगेन देहिनम् समस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादा कालस्य निद्राभिस्तरिविधान् विध्नाति भारत सत्त्वं सुखे संजयति ज कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजसत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाशः उपजायते ज्ञानं यदा तदा विद्या ते विद्धं सत्त्वमित्युत लोभं प्रवृत्तिरारम्भ कर्मणां समस्पृहा रजस्येतानि जायन्ते वृद्धे भरतर्षभ अप्रकाशो प्रवृत्तश्च प्रमादो मोह एव च तस्मै एतानि जायन्ते विवृद्धे कुरुनन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहवित् तद्योत्मविदां लोका बलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गस्य जायते तथा प्रलीनतस्मसि मूढयोनिषु जायते कर्मणा सुकृत्यस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःख अज्ञानं तमसः फलम् सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहो तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठं राजस जघन्यगुणवतस्तस्ता
अधो गच्छन्ति तामस नान्यं गुणेभ्य कर्तारं यदा दृष्टानुपश्यति गुणे भयश्च परं वेति मदभावं सोऽधिगच्छति गुणानेतान् नेतान् चित्य त्रिन्दे हि देह समुद्भवान् जन्म मृत्यु जरा दुःखे विमुक्तो अमृतमश्नुते कैलिर्गे त्रीन् गुणा नेता नतीतो भवति प्रभो हिमाचारा कथं चेतात् गुणान् नीति वर्तते। श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनो गुणये च विचाल्यते गुणा वर्तन्ते इत्येव यो वा तिष्ठति निङ्गते तम दुःख सुख स्वस्थं त्वं लोष्टास्म काञ्चन तुल्यप्रिया प्रियो धीरस् तुल्यनिन्दात्मसंस्तुति मानापमनयोः तुल्यो मित्रापि पक्षयो सर्वारंभ परित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्ति योगेन सेवते स्वगुणान् समित्तेन ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहं मिथ्याश्च व्ययस्य च शाश्वतस्य च धर्मस्य सुखस्य कान्तिकस्य च ओम तत्सत् श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे गुणत्रय विभागयो नाम चतुर्दश अध्यायः अतः पंचदशो अध्यायः श्रीभगवानुवाच ऊर्ध्वमूला मदशाखा स्वतं प्राहुर्व्ययम् छन्दांसि पर्णानि यस्तं वेद स वेदवित् अधश्च ऊर्ध्वा प्रसृताश्च शाखा गुणा प्रबद्धा विषय प्रवाला अधश्च मूल्यानुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमेष्यं ततोपलभ्यते नान्तो न चादिन् च सम्प्रतिष्ठा अस्त्वत्तमेनं सुविरूढमूला वसङ्गशस्त्रेण दृढेन चित्वा तथा पदं तत्त्वपरिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूय तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवृत्तिं रसता पुराणि निर्माणमोहा हितसङ्गदोषा अध्यात्म नित्या विनिवृत्त कामा द्वन्द्वे विमुक्ता सुख दुःख संगे गच्छन्त गूढ़ा पदं व्ययं तत् न तद्भासते सूर्यो न शशाङ्को न पावक यद्गत्वा निवर्तन्ते तद्धामं परमं मम ममेवांसु जीवलोके जीवभूतः सनातन मम षष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामं निश्चुर मतीश्वर ग्रहत्वेतानि संयाति वायुर्गन्धानि भासय श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो ज्ञोगिनश्चेन तसन्त्ययत्मवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त चेतसः यदादित्यगतं तेजो जगत् भास्यतेऽखिलं यच्चन्द्रमसि यच्चाग्नो तत्तेजो विद्यमामकम् गामावस्य च भूतानि धारायं ममोजसा पुष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणपानसमायुक्तः पञ्चमेनं चतुर्विधं सर्वस्य चाहं हृदि सन्नविष्टो मत्तः स्मृतिज्ञानसमोहनं च वेदेश्च सर्वे अमेव वेद्यो वेदान्तकृत्वेद विदेह चाहम् द्वामिमो पुरुषो लोके चरः अक्षर एव च चरः सर्वाणि भूतानि कूटस्थो अक्षर उच्यते उत्तमा पुरुषस्त्वन्यं परमात्मेत्यादुहारत यो लोकत्रयमभाविष्य वृत्तव्य ईश्वरः यस्मात् अक्षरमतीतोऽहं चरादपि चोत्तम अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तम यो मामेव सम्मूढो जानाति पुरुषोत्तमं स सर्वविद्वजित्यति मां सर्वभावेन भारत इति गुह्यतं शास्त्रमिदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमानस्तव कृतकृतश्च भारत ओम तत्सत् श्रीमद्भगवद्गीता उपनिषदस्तु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे पुरुषोत्तम योगे नाम पंचदशो अध्यायः अथ षोडशो अध्यायः श्रीभगवानुवाच अभयं तत्त्वा संशुद्धि ज्ञान योग व्यवस्थिता
दानं दमस्य यज्ञस्य स्वाध्याय तप आर्जवम् अहिंसा सत्यम क्रोधस्त्याग शान्तिरपैशुनम् दया भूतेष्वलोलुप्तम् मार्दवम् हीरचापलम् तेज क्षमादिति शौच मद्रोहो नातिमानिता भवन्ति सम्पदं देवी देवीं विजातश्च भारत दम्भो दर्पोऽभिमानश्च क्रोधा पारुष्यमेव च अज्ञानं चाभिजातश्च पार्थं सम्पदमासुरीं देवी विमोक्षाय निबन्धया सुरीमता मातुमा सम्पदं देवी विजातोऽसि पाण्डव द्वौ भूतसर्गो लोकेऽस्मिन् देव आसुर एव च देवो विस्तरसा प्रोक्त आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जना न विदुरासुरा न शोचं नापि चाचारो न सत्यं तेषु विद्यते असत्यं प्रतिष्ठं ते जगताहुरनीश्वरम् अपरस्परं सम्भूतं किं मन्य काम हेतुकम् एतां दृष्टिम् वस्तभ्य नष्टात्मानो अल्पबुद्धय प्रभवन्त्युग्रकर्माणं क्षयाय जगतो हिता काममाश्रित्य दुष्पूरं दम्भमानमदान्विता मोहात् गृहीत्वा सद्ग्राह्य प्रवन्तेषु चिप्रता चिन्तां परिमेयां च प्रलयान्तावुपाश्रिता कामोपभोगपरमा एतावदति निश्चिता आशापाशस्तते बद्धा कामक्रोधा परायण गृहन्ते कामभोगार्थ मन्यानेऽर्थ संजयान् इदमद्य मया लब्धमिमं प्राप्य च मनोरथम् इदमस्तीदमपि मे भविष्यन्ति पुनर्धनम् असो मया हतं सत्तु निश्चये चापरानपि ईश्वरो अहमयं भोगी सिद्धोऽयं बलवान् सुखी आडयोभिजिन्वानस्मि कौन्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिश्च चित्तज्ञान विमोहिता अनेकचित्तविभ्रान्ता मोहजाला समाविता प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसंभाविता स्तब्धा धनमान मदान्विता यजन्ते नाम यज्ञस्ते दम्भेन नाविधिपूर्वकम् अहंकार बलं दर्पं कामक्रोधं च संश्रिता ममात्मपरदेहेषु प्रदिशन्तो अभ्यसूयका तानहं दिशतं क्रूरान् संसारेषु नराधमां क्षिपाम्यज्य अस्त्र शुभानां सुरस्वेव योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि च जन्मनि माम पाप्येव कौन्तेय ततो यान्त्यधमां गतिं त्रिविधं नरकस्येदं द्वारं नासनमात्मना कामक्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्त कौन्तेय तमोद्वारा त्रिभिर्नर आचर्यात्मना श्रेयस्ततो याति परां गतिम् यं शास्त्रविधिमुत्सृज्य वर्तते कामकारत न स सिद्धिं वाप्नोति न सुखं न परां गतिम् तस्मात् शास्त्रं प्रमाणं ते कार्यकार्याव्यवस्थितो ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ओं तत्सत् श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन देवासुर संपद विभागयोग नाम षोडशोऽध्यायः अतः सप्तदशोऽध्यायः अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विता तेषां निष्ठा तु का कृष्ण सत्त्वमाहुरजस्तमः श्रीभगवानुवाच त्रिविधा भवति श्रद्धाधीनां सा स्वभावजा सत्त्वकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषो यो नच्छ्रद्धं स एव स यजन्ते सात्विका देवा यन्नक्षरच्छांसि राजसा प्रेतान् भूतगणाश्चान्ये यजन्ते तामसा जना अशास्त्रविहितं घोरं तप्यन्ते ये तपो जना दम्भा अहंकार संयुक्ता कामरागा बलान्विता कर्षयन्ता शरीरस्थं भूतग्रामं चेतसा मां चैवान्य शरीरस्थं तान् वध्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रिय यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु आयुसत्त्वबलारोग्य सुखप्रीतिविवर्धना तस्या स्निग्धा स्थिराद्य आहारा सात्विकप्रिया कट्वं लवणास्तीक्ष्ण रुक्षविदाहिना आहारा राजसस्येष्टा दुःखशोका कामय प्रदा
यातयामं गतं रसं भूतिं परिषितं च यत् उच्छिष्टमपि चामेद्यं भोजनं तामसप्रियम् अफलं अफलाकाङ्क्षियज्ञो विधिदिष्टो न युज्यते यस्तवयमेवेति मनः समाधाय स सात्विक अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् यज्यते भरतश्रेष्ठ तं यज्ञ विधिराजसम् विधिहीनामशिष्टानां मन्त्रहीनावदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विज गुरुप्राज्ञा पूजनं शौचमार्जवम् ब्रह्मचर्य अहिंसां च शारीरं तप उच्यते अनद्वेगकरं वाक्यं सत्यं प्रेहितं च यत् स्वाध्याय अभ्यसनं चैवं वाङ्मयं तप उच्यते मना प्रसाद सौम्यत्वं मौनमात्मा विनिग्रह भाव संशुद्ध तपो मान समुच्यते श्रद्धया परयो तप्तं तपस् त्रिविधं नरे अफलाकाङ्क्षिभिः युक्ते सात्विकं परिचक्षते सत्कार मान पूजार्थं तपोदम्भेन चैव यत् क्रियते तदिहं प्रोक्तं राजसं चलमं ध्रुवं मूढाग्राहेणात्मानो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामं सुमदाहृतम् दातव्यमिति यद्दानं दीयते अनुपकारिणे देशकाले च पात्रे च तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिकृष्टं तद्दानं राजसं स्मृतम् अदेशकाले यद्दानं पात्रे भयश्च दीयते असत्कृतम् अवज्ञातं तत्राम सुमदाहितम् ओम तत्सदिति निर्देशो ब्रह्मण स्त्रिविधा स्मृता ब्राह्मणस्तेन वेदाश्च यज्ञाश्च विहिता पुरा तस्मादो मृत्युदाहृतं यज्ञदानतपक्रिया प्रवर्तन्ते विधानोक्ता सततं ब्रह्मवादिनम् तदित्ययन् विसन्धायं फलं यज्ञतपक्रिया दानक्रियाश्चित् विविधा क्रियते मोक्षकाङ्क्षिभिः तद्भावे साधुभावे च तदित्ये तत्प्रयुज्यते ततस्ते कर्मणि तथा तच्छब्द प्रार्थयुज्यते यज्ञे तपसि दाने च स्थिति तदति चोच्यते कर्म चैव तदिर्थीयं तदित्वेमेवाभिधीयते तत्सद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असद्धि उच्यते पार्थ न च तत्प्रेत्य नो इह ओम तत्सत् श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्ण अर्जुन संवादे श्रद्धात्रय विभागयोग नाम सप्तदशो अध्यायः तथा अष्टादशोऽध्यायः अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदुतं त्यागस्य च ऋषिकेश पृथक् केसि निषूदन श्रीभगवान् उवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदु सर्वकर्म फलत्यागं प्राहुस्त्यागं विचक्षणा त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणा यज्ञदान तपः कर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा त्यागो हि पुरुषव्याघ्र त्रिविधा संप्रकीर्तिता यज्ञदान तपः कर्म न त्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणम् एतन्यापि तु कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानिति मे पार्थ निश्चितं मतमुत्तमम् एतश्च तु संन्यासो कर्मणो नोपपद्यते मोहातश्च परित्याग तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागं फलं लभेत् कार्यमित्येव यत्कर्म नेतं क्रियते अर्जुन संगे त्यक्त्वा फलं चैव स त्यागः सात्विको मतः न द्विष्टा कुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वमाविष्टो मेधावी छिन्न संशय न हि देहभृतां शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी त्यागी विधीयते अनिष्टमिष्टं विष्टं च त्रिविधं कर्मणः फलं भवत्यागिनं प्रेत्य न तु
सन्यासिनां क्वचित् पंचेतानि महाबाहो कारणानि निबोध मे सांख्ये कृत्तान्ति प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठान तथा कर्ता करणं च पृथग्वदम् विविधाश्च पृथक् चेष्टा एवं चैवात्र पंचमम् शरीरवांग मनोवृत्य कर्म प्रारंभते नर न्यायं वा विपरीतं वा पंचेति तस्य हेतव तत्रैव सति कर्तारमात्मानं केवलं तु यः पश्यत् कृतबुद्धित्वान् स प्रकृति दुर्मति यस्य नाहङ्कृतो भावो बुद्धिर्यस्य निर्लिप्यते अत्वापि स इमान् लोकान् हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधं कर्म संग्रह ज्ञानं कर्मं च कर्ता च त्रिदेव गुणभेदता उच्यते गुणसंख्याने यथा वक्षुणातान्यपि सर्वभूतेषु येनेक भाव अव्यक्तमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकं पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम् यत्तु कृष्ण वेद कार्ये सक्ता हेतुकम् अतत्त्वार्थवदल्पं च तत्राम समुदाहृतम् एतं संग्रहिता मराग विदेशतः कृतम् अफल प्रेप्सुना कर्म यत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म संघारेण वा पुनः क्रियते बहुलायासं तद्राजा समुदाहृतम् अनुबन्धं चयं हिंसान् वेक्ष्यं च पौरुषं मोहादार अभ्येते कर्म यत्तात्मसमुच्यते मुक्तसंगो अहंवादी इत्युत्साह समन्वित सिद्ध्या सिद्ध्या निर्विकार कर्ता सात्विक उच्यते त्यागी कर्म फल प्रेप्सु लुब्धो हिंसात्मको शुचि हर्षकान्विता कर्ता राजस परिकीर्तिता अयुक्ता प्राकृतं स्तब्धा सटो नैष्कृतो कलश कलश विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं ततश्चैव गुणस्तत्त्रिविधं शृणु त्वच्यमानं शेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं या वेति बुद्धि सा पार्थ सात्विकी यया धर्मं च कार्यं च कार्यमेव च अयथावत् प्रजानाति बुद्धि सा पार्थ राजसी अधर्म धर्ममिति या मन्यते तमसाविता सर्वार्था न विपरीताश्च बुद्धि सा पार्थ तामसी नित्यायया धार्यते मना प्राणेन्द्रिय क्रिया योगेना व्यभिचारिण्या इति सा पार्थ सात्विकी यया तु कर्म कामार्थादित्या धार्यते अर्जुन संगेन फलाकांक्षी इति सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुच्यति दुर्मेधा यतिं सा पार्थ तामसी सुखं त्वदीदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तां च निगच्छति यत्तदग्रे विषमिव परिणामे अमृतोपमं तत्सुखं सात्विकं प्रोक्ता महात्मबुद्धिं प्रसादजम् विषयेन्द्रसंयोग्या अग्रे मितोपमं परिणामे विषमिव तत्सुखं राजसस्मृतम् यद्रगे चानुबन्धे च सुखं मोहानमात्मना निद्रालस्य प्रमोदोत्तम तत्तामं समुदाहितं न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः तत्त्वं प्रकृतिजे मुक्तं यदेभिः स्यात्रिभिर्गुणे ब्राह्मण क्षत्रिया विशां शूद्राणां च परन्तप कर्माणि पविभक्तानि स्वभावप्रभवरे गुणे तमो दमस्तप शौचं शान्तिरार्जमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजम् शौर्यं तेजो धृतिराक्षं युद्धे चाप्यपलायनं दानमीश्वरभावस्य छात्रं कर्म स्वभावजम् कृषि गौरक्ष वाणिज्यं वैश्यकर्म स्वभावजम् परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम् स्वे स्वे कर्मण्यवृता संसिद्धा लभते नर स्वकर्म निरता सिद्धि यथा विन्दन्ति दक्षिणा यथा प्रवृत्तिभूतानां येन सर्वमिदं तमं कथं स्वकर्मणा तं गच्छ
ह्रियच्च सिद्धि विन्दति मानव श्रेयान् स्वधर्मो विगुणा परधर्मान् अनुष्ठितात् स्वभावनीतं कर्म कुर्वान् वाप्नोति किल विषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भ हि दोषेण भूमिर्नाग्निरिवावृता असक्त बुद्धि सर्वत्र हितात्मा विगतस्पृह नैष्कर्म सिद्धिं परमां संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानश्चया परा बुद्धया विशुद्धया युक्तो यत्यात्मनं नियम्य च शब्दानि विषयान् त्यक्त्वा रागदेशो वेदस्य च विभक्तसेवी लघ्वासी यतवाक्यायमानस ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रित अहङ्कारं बलं दर्पं कामक्रोधं परिग्रहं विमुच्यं निर्ममं शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूता प्रसन्नात्मा न शोचति न काङ्क्षति समा सर्वेषु भूतेषु मद्भक्ति लभते परम् भक्त्या मामिभिजानाति यावन्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदन्तरम् सर्वकर्माण्यपि सदा कुर्वाणो मदव्यपाश्रय मत्प्रसादावाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्पर बुद्धिर्योगोमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् दृश्यसि अह च त्वम् अहङ्कारान् स्वस्यासि विनयक्ष्यसि यद् अहङ्कारमाश्रित्य न योश्चेति मन्यसे मिथ्ये स व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धे स्वेन कर्मणा कर्तुं नेच्छसि यन् मोहात् करिष्यश्च वशोऽपितः ईश्वरः सर्वभूतानां यदस्य अर्जुन तिष्ठति धाम्येन सर्वभूतानि यन्त्रारूढानि मायया ईश्वरः सर्वभूतानां हृदये अर्जुन तिष्ठति भ्राम्य सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परं शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्यात् गुह्यतरं मया विमस्ते तदशेषेण तदेक्षे यथा तथा कुरु सर्वगुह्यतं भूया शृणु मे परमं वच इष्टोऽसि मे दृढमति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मद्याजी मा नमस्कुरु मामवशिष्य सत्यं मे पतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वं सर्वपापेभ्यो मोक्षयिष्यामि मा शुच इदं ते न तपस्काय न भक्ताय कदाचन नानु न चाशुश्रवे वाच्यं न च मां यो विश्रूयति य इमं परमं गुह्यं मद्भक्ते विधास्यति भक्तिमयं परां कृत्वा मामे वैश्यति संशय न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमा भविता न च मे तस्मादन्य प्रियतरो भुवि अद्य यश्यति च ये इमं धर्म्यं संवादमावयो ज्ञानयज्ञेन तेनाह विस्तस्यामिति मे मति श्रद्धावानन् सूयस्य शृणुयादपि यो नर सोऽपि मुक्तः शुभालोकान् प्राप्नुयात् पुण्यकर्मणाम् कच्चिदेतक्षुतं पार्थ त्वयैकाग्रेण चेतसा कच्चित् ज्ञानसम्मोहः प्रसन्नस्ते धनञ्जय अर्जुन उवाच नष्टो मोहः स्मृतिलब्धा त्वत्प्रसादान्मयाच्युत इति अस्मि गतः सन्देहः करिष्ये वचनं तव संजय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिमं सोऽसाद्भुतं रोमहर्षणम् व्यासप्रसादाच्युतं वानेत गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयं राजान् संस्मृत्य संवादमिमम् अद्भुतं केशव अर्जुनयो पुण्यं हृष्यामि च मुहुर्मुहुः
संस्मृत्य संस्मृत्य रूपात् मत्यभुतं हरे विस्मयं मे महान् राजन् अस्यामि च पुनः पुनः। यत्र योगेश्वरो कृष्णो यत्र पार्थो धनुर्धर तत्र श्रीविजयो भूतिर्दुर्वा नीति मतिर्मम। ओम तत्सत्। श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे मोक्ष योगो नाम अष्टोदशो अध्यायः। इसी के साथ हमारी लगभग 2 घंटा 2:15 पे हमने शुरू किया और श्रीमद् भगवत गीता जी का जो श्लोक है उनको हमने पढ़ा। अभी उनके अर्थ समझने के लिए तो हमें थोड़ा और समय चाहिए। इसके लिए अभी 2 क्लासेस तो ऑलरेडी चल रहे हैं, उसमें विचार रख सकते हैं, लेकिन अभी ये यहीं पे क्लास को जो भगवत गीता है वो पूरी होती है। इसके बाद थोड़ी देर भगवान का नाम संकीर्तन, आगे। हरे कृष्ण।